ॐ श्रीगुरुभ्यो नमः। ॐ श्री परमात्मने नमः। శ్రీకృష్ణ కర్ణామృతం 81వ శ్లోకం నుండి 90వ శ్లోకం వరకు. सोऽयं मुनीन्द्रजनमानसतापहारी सोऽयं मदव्रजवधू वसनापहारी सोऽयं तृतीयभुवनेश्वर दर्पहारी सोऽयं मदीयहृदयाम्बुरुहापहारी सर्वज्ञत्वे च मौढ्ये च सार्वभौममिदं मम निर्विशन्नयनं तेजो निर्वाणपदमश्नुते कृष्णानमेतत्पुनरुक्तशोभम् उष्णेतरांशोरुदयं मुखेन्दोः तृष्णाम्बुराशिं द्विगुणीकरोति कृष्णाह्वयं किञ्चन जीवितं मे तदेतदाताम्रविलोचनश्री सम्भाविताशेष विनम्रवर्गम् मुहुर्मुरारेर्मधुराधरोष्टम् मुखाम्बुजं चुम्बति मानसं मे करौ शरदुदञ्चिताम्बुज विलासशिक्षा गुरु पदौ विबुधपादपप्रथम पल्लवोल्लङ्घिनौ दृशौ दलितदुर्मदत्रिभुवनोपमानश्रियौ विलोक्य सुविलोचनामृतमहो महच्चैषवम् आचिन्वानमहन्यहन्यहनि साकारान् विहारक्रमान् आरुन्धानमरुन्धति हृदयम् अप्यार्द्रस्मितास्य श्रिया आतन्वानमनन्यजन्मनयन श्लाघ्यामनर्घ्यां दशाम् आमर्दं व्रजसुन्दरी स्तनतटी साम्राज्यमाजृम्भते समुच्छ्वसितयौवनं तरलशैशवालङ्कृतं मदच्छुरितलोचनं मदनमुग्धहासामृतं प्रतिक्षणविलोकनं प्रणयपीतवं श्रीमुखं जगत्त्रयविमोहनं जयति मामकं जीवितम् चित्रं तदेतच्चरणारविन्दम् चित्रं तदेतन्नयनारविन्दम् चित्रं तदेतद्वदनारविन्दम् चित्रं तदेतत्पुनरम्बचित्रम् अखिलभुवनैकभूषणम् अधिभूषितज्जलधि दुहितृकुचकुम्भम् व्रजयुवती हारावळी मरकतनायक महामणिं वन्दे कान्ताकचग्रहण विग्रह बद्धलक्ष्मी खण्डाङ्गरागरसरञ्जित मञ्जुलश्री गण्डस्थली मुकुरमण्डल खेलमाना घर्माङ्कुरं किमपि खेलति कृष्णतेजः।
హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.